तृतीयः सर्गः लङ्काधिदेवता विजयः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः। निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः। रम्यकाननतोयाढ्यां पुरीं रावणपालितां शारदाम्बुधप्रख्यैर्भवनैरुपशोभितां सागरोपमनिर्घोषां सागरानिलसेवितां स्वपुष्पबलसंगुप्तां यथैव विटपावतीं चारुतोरणनिर्यूहां पाण्डरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सामिद्व्यद्घनाकीर्णां ज्योतिर्गणनिषेवितां मन्दमारुतसञ्चारां यथा चाप्यमरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसारिट्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैर्राजतामलपाण्डरैः वैडूर्यतलसोपानैः स्फाटिकान्तरपांशुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्गुष्ठैर्राजहंसनिषेवितैः तोर्याभरणनिर्घोषैः सर्वतः प्रतिनादितां वस्वो साराप्रतिमां समीक्ष्य नगरीं ततः खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपतेः शुभाम् अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमेर्मैन्दद्विविधयोरपि विवस्वततनूजस्य हरेश्च कुशपर्वणः ऋक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः तां रत्नवसनोपेतां गोष्ठागारवतंसकां यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषितां तां नष्टमितिमिरां दीप्तैर्भास्वैश्च महागृहैः नगरीं राक्षसेन्द्रस्य ददश स महाकपिः आतसा हरिशार्दूलं प्रविशन्तं महाबलं नगरी स्वेन रूपेण ददश पवनात्मजं सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृतारणदर्शना पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठता मुञ्चमाना महानादमब्रवीत् पवनात्मजां कस्त्वं केन च कार्येण इह प्राप्तो वनालया कथयस्वेह यत्तत्त्वं यावत् प्राणा धरन्ति ते न शक्या खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अथ तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपणयना पुरद्वारेव तिष्ठसे किमर्थं चापि मां रुद्ध्वा निर्भत्सयसि दारुणा हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञापतीक्षा दुर्धर्षा रक्षामि नगरीमिमां न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि ह्येतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितशैल इवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आपभाषेऽथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साटप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानिह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे पुरुषाक्षरं मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुं पुरीयं वानराधमा ततः स हरिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्य यथागतं ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलो लङ्काया ताडितो भृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिर्जघानैनां हनुमान् क्रोधमूर्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी
पापात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञस्तान् दृष्ट्वा विनिपातितां कृपां चकार तेजस्वी मन्यमानः स्त्रियन्तु ताम् ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाच गर्वितं वाक्यं हनुमन्तं प्लवङ्गमं प्रसीदसु महाबाहो त्रायस्व हरिसत्तम समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहन्तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीरा विक्रमेण महाबला इदं च तथ्यं शृणु वै ब्रुवत्या मे हरीश्वरा स्वयंभुवा पुरा दत्तं वरदानं यथा मम यदा त्वां वानरः कच्चिद् विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतां स हि मे समयः सौम्या प्राप्तोऽद्य तव दर्शनात् स्वयंभो विहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसाञ्चैव सर्वेषां विनाशः समुपस्थितः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां विदत्स्व सर्वकार्याणि यानि यानि वाञ्छसि प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालितां दिदृक्षया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथासुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्काधिदेवता विजयो नाम तृतीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।